జై వాసవి. శ్రీ వాసవి గురించి అందమైన చింతనలు భాగం 20. ఒక సినిమాకు పోయాము, లేదు ఒక సీరియల్ చూసాము. ఆ కథల ఒక అమ్మా నాయన ఉంట్రి, వాళ్ళకు బిడ్డలు పుట్టాను. బిడ్డలు పెరిగిన వనక బిడ్డలకు పెండ్లి చేసిరి, నస్స ఉంట్రి. వనక వాళ్ళకు బిడ్డలు పుట్టి పెండ్లి చేసిరి, నస్స ఉంట్రి. వనక ఆ బిడ్డలకు ముమ్మనముడు మనమరాలంతా పుట్టి పెండ్లి చేసిరి, నస్స ఉంట్రి. ఇట్లనే కథ పోతా ఉంటే ఓరేన చూస్తురా, కథల విల్లడు రావల, కుటుంబము కష్టపడవల. ఆ కష్టానికి దాంట్లోగా పోయినవనక వాళ్ళు సంతోషం పడవల. అప్పుడుదా కథ అట్లానేదే స్వారస్యంగా ఉన్న కదా. రామాయణముల రాముడు మట్టం ఉంటే కావ్యం అయ్యినా రావణుడు రావల కదా. మహాభారతముల పాండవర్கள் మట్టం ఉంటే కావ్యం అయ్యినా గౌరవర్கள் రావల కదా. కంద పురాణాల పద్మాసురుడు వచ్చినాడు కదా. మన భారతదేశానికి బ్రిటిష్ వాడు వచ్చినాడు కదా. ఇష్టం మట్టం ఉండేది అట్లా అనేది గుంట నీళ్ళు. కష్టాలు ప్రవాహంగా అవి సాధించి జయమైతే అప్పుడు అది ఏటి నీళ్ళు. అదే విధముగా ఎక్కువ శక్తిని ఎక్కువగా లోకానికి చుంచవలనసి వాసవి పురాణాల వచ్చిన కష్టాన్ని పేరు ఏం తెలుసునా? వాడు వేంగినాటు రాజకుమారుడు, రాజా మహేంద్రపురమైన రాజావాడు విష్ణువర్ధుడు అట్లా అనేది పేరు. వీరాది వీరుడు ఈ విష్ణువర్ధనుడే వాసవి పురాణ విల్లడు. వయసులకు ఆ ఊళ్వినే అట్లానే దానోడ రూపడు. వీడే అగ్ని ప్రవేశ కార్యము నిమిత్తముగా కార్యమైన వాడు. మనకు కులదేవత దొరికేదానికి వీడే కార్యన కర్తడు. కథ కావ్యం అయ్యేదానికి కార్యకుడు వీడే. వీడిని పెట్టియే శివశంకరుడు వైశ్య గొప్పదనమనంతా లోకానికి చూంచున్నాడు. వాసవి తల్లి జీవ త్యాగాన్ని చూంచున్నాడు వీడే. వైశ్యుల అందరోడ జీవ త్యాగాన్ని చూంచినవాడు వీడే. పుణ్య పురాణ సంభవాలకు ముఖ్యమైన వాడు విష్ణువర్ధుడు. మళ్ళీ రేపు చూస్తామనా. జై వాసవి. లోక సమస్త సుఖినో భవంతు. ఓం ఓం ఓం. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. గురుర్బ్రహ్మ గురుర్విష్ణుః గురుర్దేవో మహేశ్వరः గురుర్సాక్షాత్ పరం బ్రహ్మ తస్మై శ్రీ గురవే నమః. பொற்சலங்கை குலுங்க வரும் பாலகணபதி பொங்கும் இன்பம் தந்தருள்வாய் எந்த நாளுமே. பொற்சலங்கை குலுங்க வரும் பாலகணபதி பொங்கும் இன்பம் தந்தருள்வாய் எந்த நாளுமே. தருணத்திலே நம்மை காக்கும் தருண கணபதி, தருணத்திலே நம்மை காக்கும் தருண கணபதி, சங்கடங்கள் தீர்த்து வைக்கும் சதுர்த்தி கணபதி, சங்கடங்கள் தீர்த்து வைக்கும் சதுர்த்தி கணபதி. நர்தனமே ஆடுகின்ற நர்தன கணபதி, நர்தனமே ஆடுகின்ற நர்தன கணபதி, நன்மை பல செய்கின்ற நவநீத கணபதி, நன்மை பல செய்கின்ற நவநீத கணபதி. வல்லமையே தான் தருவாய் வல்லப கணபதி, வல்லமையே தான் தருவாய் வல்லப கணபதி, வரம் தந்து நம்மை காக்கும் வாதாபி கணபதி, வரம் தந்து நம்மை காக்கும் வாதாபி கணபதி. மங்களமே தந்திடுவாய் பிங்கள கணபதி, மங்களமே தந்திடுவாய் பிங்கள கணபதி, பிள்ளை வரம் தந்திடுவாய் சந்தான கணபதி, பிள்ளை வரம் தந்திடுவாய் சந்தான கணபதி. உயிர்களையே காத்து நிற்கும் ஊர்துவ கணபதி உயிர்களையே காத்து நிற்கும் ஊர்துவ கணபதி சிந்தையிலே குடியிருக்கும் உச்சிஷ்ட கணபதி சிந்தையிலே குடியிருக்கும் உச்சிஷ்ட கணபதி பொற்சலங்கை குலுங்க வரும் பால கணபதி பொங்கும் இன்பம் தந்தருள்வாய் எந்த நாளுமே தருணத்திலே நம்மை காக்கும் தருண கணபதி தருணத்திலே நம்மை காக்கும் தருண கணபதி சங்கடங்கள் தீர்த்து வைக்கும் சதுர்த்தி கணபதி சங்கடங்கள் தீர்த்து வைக்கும் சதுர்த்தி கணபதி. வாசவ்யை ச வித்மஹே குசுமபுத்ர்யை ச தீமஹி தன்னோ கன்யகா பிரச்சோதயாத். வாசவ்யை ச வித்மஹே குசுமபுத்ர்யை ச தீமஹி தன்னோ கன்யகா பிரச்சோதயாத். வாசவ்யை ச வித்மஹே குசுமபுத்ர்யை ச தீமஹி தன்னோ கன்யகா பிரச்சோதயாத். ஸ்ரீ லலிதா சஹஸ்ரநாம ஸ்தோத்ரம். ध्यानम् सिन्दूरारुणविग्रहां त्रिनयनां माणिक्यमौली स्फुरत् तारानायकशेखरां स्मितमुखीम् आपीनवक्षोरुहां पाणिभ्यामणिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिकाम्। अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानीं। ध्यायेत् पद्मासनस्तां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसत्हेमपद्माम्बराङ्गीं सर्वालङ्कारयुक्तां सततमभयतां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रधात्रीं सकुङ्कुमविलेपनामलिकचुम्बिकस्तूरिकां समन्तहसितेक्षणां शचरचापपाशाङ्कुशाम् अशेषजनमोहिनीम् अरुणमाल्यभूषाम्बरां जपाकुसुमभासुरां जपविधौ स्मरेदम्बिकाम्। ॐ ऐं ह्रीं श्रीं श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नाग सौगन्धिकलसत्कचा कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राज दळिकस्थलशोभिता मुखचन्द्रकलङ्काभ मृगनाभि विशेषका वदनस्मरमाङ्गल्य गृहतोरणचिल्लिका वक्त्रलक्ष्मी परिवाह चलन्मीनाभलोचना नवचम्पकपुष्पाभ नासादण्डविराजिता ताराकान्तितिरस्कारी नासाभरणभासुरा कदम्बमञ्जरी क्लुप्त कर्णपूरमनोहरा ताटङ्गयुगलीभूत तपनोडुपमण्डला पद्मरागशिलादर्श परिभाविकपोलभूः नवविद्रुमबिम्बश्री न्यक्कारी रदनच्छदा शुद्धविद्याङ्कुराकार द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोद समाकर्षदिकन्दर निजसल्लाभमाधुर्य विनिर्भत्सितकच्छपी मन्दस्मितप्रभापूर मज्जत्कामेश मानसा। अनाकलित सादृश्य चिबुक श्री विराजिता कामेश बद्ध मांगल्य सूत्र शोभित कंदरा कनकांगद केयूर कमनीय भुजान्विता रत्नग्रैवेय चिंताकलोल मुक्ता फलान्विता कामेश्वर प्रेम रत्न मणि प्रतिपणस्थनी नाभ्यालवाल रोमाली लता फलकुचद्वयी लक्ष्य रोमलता धारता समुन्नेय मध्यमा स्तनभारदळन्मध्य पट्टबन्धवलित्रया अरुणारुण कौशुम्ब वस्त्रभास्वत्कटीतटी रत्नकिङ्किणिकारम्य रशना दामभूषिता कामेश ज्ञात सौभाग्य मार्दवोरुद्वयान्विता माणिक्य मुकुटाकार जानुद्वय विराजिता इन्द्रगोप परिक्षिप्त स्मरतूणा भजङ्गिका गूढगुल्फा कूर्म पृष्ठ जयिष्णु प्रबदान्विता नकदीदिति सञ्चन्न नमज्जनतमो गुणा पदद्वय प्रभाजाल पराकृत सरोरुहा सिञ्जानमणि मञ्जीर मण्डित श्रीपदाम्बुजा मराळी मन्दगमना महालावण्य शेवदिः सर्वारुणानवत्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा सुमेरुमध्य शृङ्गस्था श्रीमन्नगरनायिका चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवी संस्था कदम्बवनवासिनी सुधासागर मध्यस्था कामाक्षी कामदायिनी देवर्षि गणसङ्गात स्तूयमानात्मवैभवा भण्डासुरवधोत्युक्त शक्तिसेना समन्विता सम्पत्करी समारूढ सिन्दूर व्रज सेविता अश्वारूढाधिष्ठिताश्वकोटिकोटिभिरावृता चक्रराजरथारूढ सर्वायुध परिष्कृता गेयचक्ररथारूढ मन्त्रिणी परिसेविता किरिचक्ररथारूढ दण्डनाथा पुरस्कृता ज्वालामालिनी काक्षिप्त वह्नि प्राकार मध्यगा भण्ड सैन्यवधोत्युक्त शक्ति विक्रमहर्षिता नित्या पराक्रमाटोप निरीक्षण समुत्सुका भण्डपुत्रवधोत्युक्त बाला विक्रमनन्दिता मन्त्रिण्यम्बा विरचित विषङ्ग वदतोषिता विशुग्र प्राणहरण वाराही वीर्यनन्दिता कामेश्वर मुखालोक कल्पित श्रीगणेश्वर महागणेश निर्भिन्न विघ्नयन्त्र प्रहर्षिता भण्डासुरेन्द्र निर्मुक्त शस्त्र प्रत्यस्त्रवर्षिणि कराङ्कुलिनकोत्पन्न नारायण दशाकृतिः महापाशुपतास्त्राग्नि निर्दग्धासुरसैनिका कामेश्वरास्त्र निर्दग्ध सबण्ढासुर शून्यका ब्रह्मोपेन्द्र महेन्द्रादि देव संस्तुत वैभवा हरनेत्राग्नि संदग्ध काम सञ्जीवनौषधिः श्रीमद्वाग्भवकूटैक स्वरूप मुख पङ्कजा कण्ठादक्कटि पर्यन्त मध्यकूटस्वरूपिणी शक्तिकूटैकतापन्न कट्यधो भागधारिणी मूलमन्त्रात्मिका मूलकूटत्रयकळेबरा कुलामृतैकरसिका कुलसङ्केतपालिनी कुलाङ्गणा कुलान्तस्था कौलिनी कुलयोगिनी अकुला समयान्तस्था समयाचार तत्परा मूलाधारैकनिलया ब्रह्मग्रन्थिविभेदिनी मणिपूरान्तरुदिता विष्णुग्रन्थिविभेदिनी आज्ञाचक्रान्तरालस्था रुद्रग्रन्थिविभेदिनी सहस्राराम्बुजारूढा सुधासाराभिवर्षिणी तटिल्लता समरुचिः षट्चक्रोपरि संस्थिता महाशक्तिः कुण्डलिनी बिसतन्तुतनीयसी भवानी भावनागम्या भवारण्यकुटारिका भद्रप्रिया भद्रमूर्तिर्भक्तसौभाग्यदायिनी भक्तिप्रिया भक्तिगम्या भक्तिवश्या भयापहा शाम्भवी शारदाराध्या शर्वाणी शर्मदायिनी शाङ्करी श्रीकरी साध्वी शरच्चन्द्रनिभानना। शातोदरी शान्तिमती निराधारा निरञ्जना। निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया नित्यशुद्धा नित्यबुद्धा निरवध्या निरन्तरा निष्कारणा निष्कळङ्का निरुपाधिर्निरीश्वरा नीरागा रागमतनी निर्मदा मदनाशिनी निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी निर्ममा ममता हन्त्री निष्पापा पापनाशिनी निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी निस्संशया संशयज्ञी निर्भवा भवनाशिनी निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी निर्नाशा मृत्युमतनी निष्क्रिया निष्परिग्रहा निष्तुला नीलचिकुरा निरपाया निरत्यया दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा दुष्टदूरा दुराचार शमनी दोषवर्जिता सर्वज्ञा सान्द्रकरुणा समानाधिकवर्जिता सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मणि माहेश्वरी महादेवी महालक्ष्मीर्मृडप्रिया महारूपा महापूज्या महापातकनाशिनी महामाया महासत्त्वा महाशक्तिर्महारतिः महाभोगा महैश्वर्या महावीर्या महाबला महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी महातन्त्रा महामन्त्रा महायन्त्रा महासना महायागक्रमाराध्या महाभैरवपूजिता महेश्वर महाकल्प महाताण्डव साक्षिणी महाकामेश महिषी महात्रिपुरसुन्दरी चतुष्षष्ट्युपचाराढ्या चतुष्षष्टिकलामयी महाचतुष्षष्टिकोटियोगिनी गणसेविता मनुविद्या चन्द्रविद्या चन्द्रमण्डलमध्यगा चारुरूपा चारुहासा चारुचन्द्रकलाधरा चराचर जगन्नाथा चक्रराजनिकेतना पार्वती पद्मनयना पद्मरागसमप्रभा पञ्चप्रेतासनासीना पञ्चब्रह्मस्वरूपिणी चिन्मयी परमानन्दा विज्ञानगणरूपिणी ध्यानध्यातृध्येयरूपा धर्मा धर्मविवर्जिता विश्वरूपा जागरिणी स्वपन्ती तैजसात्मिका सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी संहारिणी रुद्ररूपा तिरोधानकरीश्वरी सदाशिवानुग्रहदा पञ्चकृत्यपरायणा भानुमण्डलमध्यस्था भैरवी भगमालिनी पद्मासना भगवती पद्मनाभसगोदरी उन्मेष निमिषोत्पन्न विपन्न भुवनावली सहस्रशीर्षवदना सहस्राक्षी सहस्रपात् आब्रह्मकीटजननी वर्णाश्रमविधायिनी निजाज्ञारूपनिगमा पुण्या पुण्यफलप्रदा श्रुतिसीमन्तसिन्दूरी कृतपादाब्जधूलिका सकलागमसन्दोह शुक्तिसम्पुटमौक्तिका पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी अम्बिकानादिनिधना हरिब्रह्मेन्द्र सेविता नारायणी नादरूपा नामरूपविवर्जिता ह्रीङ्कारी ह्रीमती हृद्या हेयोपादेयवर्जिता राजराजार्चिता राज्ञी रम्या राजीवलोचना रञ्जनी रमणी रस्या रणत्किङ्किणी मेखला रमा रागेन्दुवदना रतिरूपा रतिप्रिया रक्षाकरी राक्षसज्ञी रामा रमणलम्पटा काम्या कामकलारूपा कदम्बकुसुमप्रिया कल्याणी जगती कन्दा करुणारससागरा कलावती कलालापा कान्ता कादम्बरी प्रिया वरदा वामनयना वारुणी मदविह्वला विश्वाधिका वेदवेद्या विन्ध्याचलनिवासिनी। विधात्री वेदजननी विष्णुमाया विलासिनी। क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी क्षयवृद्धिविनिर्मुक्ता क्षेत्रपालसमर्चिता। विजया विमला वन्ध्या वन्दारुजनवत्सला वाग्वादिनी वामकेशी वह्निमण्डलवासिनी। भक्तिमत्कल्पलतिका पशुपाशविमोचिनी संहृता शेषपाषण्डा सदाचारप्रवर्तिका। तापत्रयाग्निसन्तप्त समाह्लादनचन्द्रिका तरुणी तापसाराध्या तनुमध्या तमोपहा। चितिस्तत्पदलक्ष्यार्था चिदेकरसरूपिणी स्वात्मानन्दलवीभूत ब्रह्माध्यानन्दसन्ततिः। परा प्रत्यक्चितिरूपा पश्यन्ती परदेवता मध्यमा वैकरीरूपा भक्तमानसहंसिका। कामेश्वर प्राणनाडी कृतज्ञा कामपूजिता शृङ्गाररससम्पूर्णा जया जालन्धरस्थिता। ओड्याणपीठनिलया बिन्दुमण्डलवासिनी रहोयागक्रमाराध्या रहस्तर्पणतर्पिता। सद्यप्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता षडङ्गदेवतायुक्ता षाड्गुण्यपरिपूरिता। नित्यक्लिन्ना निरुपमा निर्वाणसुखदायिनी नित्या षोडशिकारूपा श्रीकण्ठार्धशरीरिणी। प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी। व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी महाकामेश नयन कुमुदाह्लादकौमुदी। भक्तहार्दतमो भेद भानुमत् भानुसन्ततिः शिवधूती शिवाराध्या शिवमूर्तिः शिवङ्करी। शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता अप्रमेया स्वप्रकाशा मनोवाचामगोचरा। चिच्चक्तिचेतना रूपा जडशक्तिर्जडात्मिका गायत्री व्याहृतिः सन्ध्या द्विजबृन्दनिषेविता। तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निस्सीममहिमा नित्य यौवना मदशालिनी। मदगूर्णितरक्ताक्षी मदपाटलकण्ठभूः चन्दनद्रवदिग्धाङ्गी चाम्पेयकुसुमप्रिया। कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी कुलकुण्डालया कौळमार्गतत्परसेविता। कुमारगणनाथाम्बा तुष्टिः पुष्टिर्मतिर्धृतिः शान्तिस्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी। तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयाचलवासिनी। सुमुखी नलिनी सुब्रूः शोभना सुरनायिका कालकण्ठी कान्तिमती क्षोभिनी सूक्ष्मरूपिणी। वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी। विशुद्धिचक्रनिलया रक्तवर्णा त्रिलोचना कट्वाङ्गादिप्रहरणा वदनैकसमन्विता। पायसान्नप्रिया त्वक्स्था पशुलोकभयङ्करी अमृतादिमहाशक्ति संवृता डाकिनीश्वरी। अनाहताब्जनिलया श्यामाभावदनद्वया दंष्ट्रोज्ज्वलाक्षमालादिधरा रुधिरसंस्थिता। कालरात्र्यादिशक्त्यौघ वृता स्निग्धौदनप्रिया महावीरेन्द्रवरदा राकिण्यम्बा स्वरूपिणी। मणिपूराब्जनिलया वदनत्रयसंयुता वज्रादिकायुधोपेता डामर्यादिभिरावृता। रक्तवर्णा मांसनिष्ठा गुडान्नप्रीतमानसा समस्तभक्तसुखदा लाकिण्यम्बा स्वरूपिणी। स्वाधिष्ठानाम्बुजगता चतुर्वक्त्रमनोहरा शूलाद्यायुधसम्पन्ना पीतवर्णातिगर्विता। मेदोनिष्ठा मधुप्रीता बन्धिन्यादिसमन्विता दध्यन्नासक्तहृदया काकिनी रूपधारिणी। मूलाधाराम्बुजारूढा पञ्चवक्त्रास्ति संस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता। मुद्गौदनासक्तचित्ता शाकिन्यम्बा स्वरूपिणी। आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना। मज्जा संस्था हंसवती मुख्यशक्तिसमन्विता हरिद्रानैकरसिका हाकिनी रूपधारिणी। सहस्रदलपद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी। सर्वौदनप्रीतचित्ता याकिन्यम्बा स्वरूपिणी। स्वाहा स्वधा मतिर्मेधा श्रुतिस्मृतिरनुत्तमा पुण्यकीर्ति पुण्यलभ्या पुण्यश्रवणकीर्तना। पुलोमजार्चिता बन्धमोचनी बर्बरालका विमर्शरूपिणी विद्या वियदादि जगत्प्रसूः। सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी। कात्यायनी कालहन्त्री कमलाक्षनिषेविता ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा। मृगाक्षी मोहिनी मुख्या मृडाणी मित्ररूपिणी नित्यतृप्ता भक्तनिधिर्नियन्त्री निखिलेश्वरी। मैत्र्यादिवासना लभ्या महाप्रलयसाक्षिणी। पराशक्तिः परानिष्ठा प्रज्ञानगणरूपिणी माद्विपानालसा मत्ता मातृका वर्णरूपिणी। महाकैलासनिलया मृणाल मृदुदोर्लता महनीया दयामूर्तिर्महासाम्राज्यशालिनी। आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका। कटाक्षकिङ्करी भूत कमला कोटिसेविता शिरस्थिता चन्द्रनिभा बालस्तेन्द्रधनुप्रभा। हृदयस्था रविप्रख्या त्रिकोणान्तरदीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी। दरान्दोलितदीर्घाक्षी दरहासोज्ज्वलन्मुखी गुरुमूर्तिर्गुणनिधिर्गोमाता गुहजन्मभूः। देवेशी दण्डनीतिस्था दहराकाशरूपिणी प्रतिपन्मुख्यराकान्ततिथिमण्डलपूजिता। कलात्मिका कलानाथा काव्यालापविनोदिनी सचामररमावाणी सव्यदक्षिणसेविता। आदिशक्तिरमेयात्मा परमा पावनाकृतिः अनेककोटिब्रह्माण्डजननी दिव्यविग्रहा। क्लीङ्कारी केवला गुह्या कैवल्यपददायिनी त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी। त्र्यक्षरी दिव्यगन्धाढ्या सिन्दूरतिलकाञ्चिता उमा शैलेन्द्रतनया गौरी गन्धर्वसेविता। विश्वगर्भा स्वर्णगर्भा वरदा वागदीश्वरी ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रहा। सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी लोपामुद्रार्चिता लीला क्लृप्ता ब्रह्माण्डमण्डला। अदृश्यादृश्यरहिता विज्ञात्री वेद्यवर्जिता योगिनी योगदा योग्या योगानन्दा युगन्धरा। इच्छाशक्ति ज्ञानशक्ति क्रियाशक्तिस्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदसद्रूपधारिणी। अष्टमूर्तिरजा जैत्री लोकयात्रा विधायिनी एकाकिनी भूमरूपा निर्द्वैता द्वैतवर्जिता। अन्नदा वसुधा वृद्धा ब्रह्मात्मैक्यस्वरूपिणी बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दा बलिप्रिया। भाषारूपा बृहत्सेना भावा भावविवर्जिता। सुकाराध्या शुभकरी शोभना सुलभा गतिः। राजराजेश्वरी राज्यदायिनी राज्यवल्लभा। राजत्कृपा राजपीठ निवेशित निजाश्रिता। राज्यलक्ष्मी कोशनाथा चतुरंगबलेश्वरी। साम्राज्यदायिनी सत्यसन्धा सागरमेकला। दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी। सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी। देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी। सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी। सर्वोपाधिविनिर्मुक्ता सदा शिवपतिव्रता। सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी कुलोत्तीर्णा भकाराध्या माया मधुमती मही गणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी सनकादिसमाराध्या शिवज्ञानप्रदायिनी चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी नामपारायणप्रीता नन्दिविद्यानटेश्वरी मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी लास्यप्रियालयकरी लज्जारम्भादिवन्दिता भवदा वसुधा वृष्टिः पापारण्यदवानला दौर्भाग्यतूलवातूला जराध्वान्तरविप्रभा भाग्याब्धिचन्द्रिका भक्तचित्तकेकी घना घना रोगपर्वतदम्बोळिर्मृत्युदारुकुटारिका महेश्वरी महाकाली महाग्रासा महासना अपर्णा चण्डिका चण्डमुण्डा सुरनिषूदिनी क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी त्रिवर्गदात्री शुभगा त्र्यम्बका त्रिगुणात्मिका स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता दुराराध्या दुरादर्शा पाटली कुसुमप्रिया महती मेरुनिलया मन्दार कुसुमप्रिया वीराराध्या विराट्रूपा विरजा विश्वतोमुखी प्रत्यक्रूपा पराकाशा प्राणदा प्राणरूपिणी मार्ताण्ड भैरवाराध्या मन्त्रिणी न्यस्तराज्यधूः त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापरा सत्यज्ञानानन्दरूपा सामरस्य परायणा कबर्धिनी कलामाला कामधुक् कामरूपिणी कलानिधिः काव्यकला रसज्ञा रसशेवधिः पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा परञ्ज्योतिः परन्धाम परमाणुः परात्परा पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी विशृङ्खला विविक्तस्था वीरमाता वियत्प्रसूः मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी भावज्ञा भवरोगज्ञी भवचक्रप्रवर्तिनी छन्दस्सारा शास्त्रसारा मन्त्रसारा तलोदरी उदारकीर्तिरुद्धाम वैभवा वर्णरूपिणी जन्म मृत्युजरा तप्त जनविश्रान्तिदायिनी सर्वोपनिषदुत्कृष्टा शान्त्यतीता कलात्मिका गम्भीरा गगनान्तस्था गर्विता गानलोलुपा कल्पनारहिता काष्ठा कान्ता कान्तार्धविग्रहा कार्यकारणनिर्मुक्ता कामकेळीतरङ्गिता कनत्कनकताटङ्गा लीला विग्रहरूपिणी अजाक्षयविनिर्मुक्ता मुग्धा क्षिप्रप्रसादिनी अन्तर्मुखसमाराध्या बहिर्मुखसुदुर्लभा त्रयी त्रिवर्गनिलया त्रिस्ता त्रिपुरमालिनी निरामया निरालम्बा स्वात्मा रामा सुधा श्रुतिः संसारपङ्कनिर्मग्न समुद्धरणपण्डिता यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी धर्माधाराधनाध्यक्षा धनधान्यविवर्धिनी विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी अयोनिर्योनिनिलया कूटस्था कुलरूपिणी वीरगोष्ठिप्रिया वीरा नैष्कर्म्यानादरूपिणी विज्ञानकलना कल्या विदग्धा बैन्दवासना तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी सामगानप्रिया सौम्या सदा शिवकुटुम्बिनी सव्याबसव्यमार्गस्था सर्वावत्विनिवारिणी स्वस्था स्वभावमधुरा धीरा धीरसमर्चिता। चैतन्यार्घ्यसमाराध्या चैतन्यकुसुमप्रिया सदोदिता सदा तुष्टा तरुणादित्यपाटला दक्षिणा दक्षिणाराध्या दरस्मेरमुखाम्बुजा कौलिनी केवलानर्घ्य कैवल्यपददायिनी स्तोत्रप्रिया स्तुतिमती श्रुतिसंस्तुतवैभवा मनस्विनी मानवती महेशी मङ्गलाकृतिः विश्वमाता जगद्दात्री विशालाक्षी विरागिणी प्रगल्भा परमोदारा परामोदा मनोमयी व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी पञ्चयज्ञप्रिया पञ्चप्रेतमञ्चाधिशायिनी पञ्चमी पञ्चभूतेशी पञ्चशङ्क्योपचारिणी शाश्वती शाश्वतैश्वर्या शर्मदा शम्भुमोहिनी धराधरसुता धन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता शमात्मिका बन्धूककुसुमप्रख्या बाला लीला विनोदिनी सुमङ्गली सुखकरी सुवेषाढ्या सुवासिनी सुवासिन्यर्चन प्रीता शोभना शुद्धमानसा बिन्दुतर्पण सन्तुष्टा पूर्वजा त्रिपुराम्बिका दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी योनिमुद्रा त्रिकण्डेशी त्रिगुणाम्बा त्रिकोणगा अनघाद्भुतचारित्रा वाञ्छितार्थप्रदायिनी अभ्यासातिशयज्ञाता षडध्वातीतरूपिणी अव्याजकरुणामूर्तिरज्ञानध्वान्तदीपिका आबालगोपविदिता सर्वानुल्लङ्घ्य शासना श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवशक्त्यैकरूपिणी ललिताम्बिका। एवं श्रीललितादेव्या नाम्नां साहस्रकं जगुः। इत्येवं नाम साहस्रं कथितं ते घटोद्भव रहस्यानां रहस्यं च ललिता प्रीतिदायकम्। अनेन सदृशं स्तोत्रं न भूतं न भविष्यति। सर्वरोगप्रशमनं सर्वसम्पत्प्रवर्धनं सर्वापमृत्युशमनं कालमृत्युनिवारणं सर्वज्वरार्दिशमनं दीर्घायुष्यप्रदायकं पुत्रप्रदमपुत्राणां पुरुषार्थप्रदायकम्। इदं विशेषात् श्रीदेव्या स्तोत्रं प्रीतिविदायकम्। ॐ पूर्णमथ पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। ஆனி மாதம் 20ஆம் நாள் பதிவு. இன்று பூணூல் பண்டிகை, அதை பற்றியும் பூணூல் அணிவதன் மகத்துவம் பற்றியும் தெரிந்து கொள்வோம். ஒரு தாய் தனது குழந்தையை காப்பது போல காயத்ரி மந்திரம் மனித மனதை சிதறவிடாமல் காக்கிறது. இந்த மந்திரத்தை சொல்லும் தகுதியை ஒருவன் அடைந்து விட்டான் என அடையாளப்படுத்துவதே பூணூலாகும். மந்திரங்களில் ராஜமந்திரம் என்று கருதப்படுவது காயத்ரி மந்திரம் ஆகும். நியமப்படி காயத்ரியை ஜபிக்கும் ஒருவர் ஞானத்திலும் தேஜஸிலும் சிறந்தவராக இருப்பார். பூணூல் அணிந்த பின் அதை அணிபவர் ஒரு புதிய பிறப்பை எய்துவதாக இச்சடங்கிற்கு பொருள் கூறப்படுகிறது. முதலில் பூணூல் அணியும் சடங்கை உபநயனம் என்று கூறுகிறார்கள். இப்பூணூலானது சிவன் விஷ்ணு பிரம்மாவையும் சக்தி லக்ஷ்மி சரஸ்வதி இவர்களையும் நினைவூட்டுவது ஆகும். அது மட்டுமன்றி வேதம் சொல்கின்ற மனித குணங்களான சத்வ ரஜஸ் தாமசம் ஆகிய மூன்று மனித குணங்களையும் ஞாபகப்படுத்துகிறது. முக்காலத்தையும் விழிப்பு, கனவு, அமைதி ஆகிய மூன்று அவஸ்தைகளையும் இது காட்டுகிறது. மூன்று நூல்களையும் இணைத்து போடும் முடிச்சிற்கு பிரம்ம முடிச்சு என்று பெயர். மனித உடலில் ஓடும் இடகலை, பின்கலை, சூக்ஷ்ம நாடிகள் குண்டலினி சக்தியிலிருந்து துவங்குவதையும் பிரம்ம முடிச்சு உருவகமாக காட்டுகிறது. இந்த பூணூலிற்கு பவித்ரம் என்றும் யக்ஞோபவீத்தம் என்றும் பெயர்கள் உண்டு. இதனை 4 வர்ணத்தவரும் அணிய வேண்டும் என்று பிரமாணங்கள் கூறுகின்றன. ஆகவே ஆவணி மாதம் பௌர்ணமி அவிட்ட நட்சத்திரம் இரண்டும் கூடி வருகின்ற இந்த நாளில் இந்த பண்டிகை ஆவணி அவிட்டம் என்று கொண்டாடப்படுகிறது. அன்று வீட்டில் உள்ள திருமணமானவர்கள், உபநயனம் செய்து கொண்டவர்கள் 3 முடிச்சுக்கள் உள்ள பூணூலையும், மற்ற ஆண்கள் சிறுவர்கள் 1 முடிச்சு உள்ள பூணூலையும் அணிந்து விருந்துண்டு மகிழ்வார்கள். புதிதாக திருமணமான ஒரு ஆண்மகனுக்கு மாமனார் வீட்டில் நல்ல மரியாதை செய்து பூணூல் அணிவித்து மகிழ்வார்கள். இது ஆண்களுக்கான ஒரே ஒரு பண்டிகையாதலால் அனைவரும் சிறப்பான விருந்துடன் விமர்சையாக கொண்டாடுவதும் வழக்கம். அடுத்த பண்டிகை நாளை பார்க்கலாம். நன்றி, வணக்கம், சுபம் சுபம் சுபம்.